नमो नमः। पूर्वं वयं सुवर्णगणिते करणसूत्रं दृष्टवन्तः। अद्य वयम् अज्ञातवर्णस्य ज्ञानार्थं सूत्रं द्रक्ष्यामः। तस्य पूर्वम् उदाहरणं पश्यामः। दशेशवर्णा वसुनेत्रमाशा अज्ञातवर्णस्य षडेतदैक्ये जातं सखे द्वादशकं सुवर्णम् अज्ञातवर्णस्य वद प्रमाणम्। तर्हि अत्र भास्कराचार्यः वदति दश ईश वर्णाः वसुनेत्रमाशाः किञ्चित् तथा षोडशकस्य तेषाम् अज्ञातवर्णस्य षडेतदैक्ये अज्ञातवर्णस्य षड् एतदैक्ये जातं द्वादशकं सुवर्णम् चेत् अज्ञातवर्णस्य वद प्रमाणम्। अज्ञातवर्णस्य प्रमाणं वद। तद्रेष सूत्रं पश्यामः। स्वर्णैक्यनिघ्नात् द्वितीजातवर्णात् स्वर्णघ्नवर्णैक्यवधैक्यहीनात् अज्ञातवर्णात् निजसंख्ययाप्तम् अज्ञातवर्णस्य भवेत् प्रमाणम्। तर्हि अत्र अस्य पूर्वं तु ऐक्यं साधनीयम्। सुवर्णैक्यनिघ्नात् द्वितीजातवर्णात् स्वर्णैक्यनिघ्नात् द्वितीजातवर्णात् स्वर्णघ्नवर्णैक्यवधैक्यहीनात्। हीनं किं? सुवर्णतद्वर्णवधैक्यहीनात् सुवर्णतद्वर्णवधैक्य दिगं 10 गुणितं 8 तर्हि अत्र तथा अत्र द्वाविंशति अधिकं 80 पुनः अत्र इत्युक्ते जातं एम् अवशिष्टं 90 अज्ञातवर्णाग्निजसंख्ययाप्तम्। अज्ञातवर्णस्य अग्निजस्य संख्यया आप्तम्। अज्ञातवर्णस्य भवेत् प्रमाणम्। अज्ञातवर्णस्य प्रमाणं भवेत्। तर्हि अग्रिमपर्याये वयम् अज्ञातवर्णज्ञानाय सूत्रं द्रक्ष्यामः। नमो नमः।